भट्टद्वारा विरचितः यः तर्कसंग्रहः तम आदाय अस्माकं विचारः प्रचलन् अस्ति। तर्कसंग्रहे इतः प्राक् उद्देश्य प्रकरणम् अस्माभिः अधीतं, ततः प्रत्यक्ष खंडस्य विचारं वयम् अकुर्मः। इदानीम् अद्य अनुमान प्रकरणस्य विचाराय वयं प्रवर्तामहे। इतः प्राक् यः प्रत्यक्ष खंडः तस्य विचारः अभवत्। बुद्धे निरूपणावसरे एव अनुभवस्य चातुर्विध्यं प्रदर्शितम्। चतुर्विधः अनुभवः चतुर्विधः प्रत्यक्षानुमित्युपपत्ति शाब्दभेदात् इति उक्तम्। तर्हि प्रत्यक्षस्य क्रमशः निरूपणं कृतं। तत्र प्रत्यक्ष ज्ञानकरणं प्रत्यक्षमिति उक्तम्। प्रत्यक्षः अनुभवः तस्य करणम् अपि प्रत्यक्षम् एव। तत्र प्रत्यक्षं ज्ञानं तस्य करणमपि प्रत्यक्षं, तच्च इंद्रियादिकम्। इंद्रियं करणम् इंद्रियम्। अत्र व्यापारः उक्तः इंद्रियार्थ सन्निकर्ष। इंद्रियार्थ सन्निकर्ष। तर्हि एतस्य प्रत्यक्षस्य लक्षणं वयम् अकुर्मः। प्रत्यक्ष ज्ञानकरणं प्रत्यक्षम्। प्रत्यक्ष ज्ञानस्य यत् करणं तदेव प्रत्यक्षम्। प्रत्यक्ष ज्ञानस्य करणानि इंद्रियाणि सन्ति, अतः इंद्रियाणि प्रत्यक्ष करणम्। तत्र इंद्रिय विषययोः यः सन्निकर्षः सम्बन्धः सः एव व्यापारः। प्रत्यक्ष ज्ञानं भवति तत् फलम्। प्रत्यक्ष ज्ञानं फलम्। प्रत्यक्ष ज्ञानस्य अपि लक्षणं कृतम्। इंद्रियार्थ सन्निकर्ष जन्यं ज्ञानं प्रत्यक्षम्। किमुक्तम्? इंद्रियार्थ सन्निकर्ष जन्यं ज्ञानं प्रत्यक्षम् इति प्रत्यक्ष प्रमायाः लक्षणं कृतं। तत्रैव यदि ईश प्रत्यक्षे एतत् लक्षणं न गच्छति चेत् ग्रंथे एव मूले परिच्छेदे लिखितं ज्ञानाकरणकं ज्ञानं प्रत्यक्षम्। एतत् प्रत्यक्षं ज्ञानं द्विविधं, निर्विकल्पं क सविकल्पक भेदात्। निर्विकल्पकम् अर्थात् निष्प्रकारकं ज्ञानं निर्विकल्पकं, सविकल्पकं सप्रकारकं ज्ञानं सविकल्पकम्। ज्ञाने यस्मिन् ज्ञाने प्रकारः वर्तते तद् ज्ञानं सविकल्पकम्। यस्मिन् ज्ञाने प्रकारः नास्ति तद् ज्ञानं निर्विकल्पकम्।
उदाहरणरूपेण वयं पश्यामः घटः इति ज्ञानं सविकल्पकम्। घटः इत्यत्र विशेषः घटः, प्रकारः घटत्वम्। घटः अर्थात घटत्व विशिष्टः घटः इत्यर्थः। तर्हि अस्मिन् ज्ञाने घटत्वं प्रकारः, घटः विशेषः, अतः एतत् ज्ञानं सप्रकारकम् अस्ति, तस्मात् तत् सविकल्पकम् इति। किञ्चित् इदम् अस्मिन् ज्ञाने प्रकारः नास्ति, प्रकारस्य प्रतीतिर् न भवति, अतः किंचित इदम इत्यादि ज्ञानम निष्प्रकारकम्, प्रकारता रहितं तज्ज्ञानम्, अतः निष्प्रकारकम्। तद् निष्प्रकारकं सप्रकारकम् इति प्रत्यक्ष ज्ञानं द्विविधम्। एतत् ज्ञानं ज्ञानोत्पादनाय एकः सन्निकर्षः अपेक्षितः। प्रत्यक्ष ज्ञान लक्षण घटकीभूतायाः सन्निकर्षः, प्रत्यक्ष ज्ञानं तस्य लक्षणं वर्तते, तस्य घटकः एकः वर्तते सन्निकर्षः। सन्निकर्षः कतिविधः? तर्हि उक्तं ससन्निकर्षः षोडः। षोडः अर्थात् षड्विधः। संयोगः, संयुक्त समवायः, संयुक्त समवेत समवायः, समवायः, समवेत समवायः, विशेषण विशेष्य भावश्चेति इति षड्विधाः सन्निकर्षाः प्रदर्शिताः। तत्र यदा कदाचित् द्रव्यस्य प्रत्यक्षं भवति, द्रव्य प्रत्यक्षे संयोगः सन्निकर्षः कारणं भवति। कदापि द्रव्यस्य प्रत्यक्षे संयोग सन्निकर्षः सन्निकर्षस्य अपेक्षा, संयोग सन्निकर्षेण द्रव्यस्य प्रत्यक्षं भवति। तर्हि द्रव्यस्य प्रत्यक्षं कानि इन्द्रियाणि कुर्वन्ति इति शङ्कायाम् एकम् इन्द्रियं चक्षुः, अपरम् इन्द्रियं त्वक्, तृतीयम् इन्द्रियं मनः। एतानि त्रीणि एव इन्द्रियाणि द्रव्यस्य प्रत्यक्षं कुर्वन्ति। चक्षुषा घटस्य प्रत्यक्षं भवति, त्वचा अपि घटस्य प्रत्यक्षं भवति। मनसा संयोग संबंधेन घटस्य प्रत्यक्षं न भवति, तर्हि मनसा आत्मनः प्रत्यक्षं भवति। मनसा आत्मनः संयोग सन्निकर्षेण प्रत्यक्षं भवति। अर्थात् त्रीणि एव इन्द्रियाणि सन्ति यानि द्रव्यं साक्षात् जानन्ति। अन्यानि इन्द्रियाणि द्रव्यस्य प्रत्यक्षं न कुर्वन्ति। अन्यानि इन्द्रियाणि केवलं गुणग्राह्यानि, गुणस्य प्रत्यक्षम् अन्यानि त्रीणि इन्द्रियाणि कुर्वन्ति। तर्हि एतानि इन्द्रियाणि तु द्रव्यप्रत्यक्षमपि कुर्वन्ति, गुणप्रत्यक्षमपि कुर्वन्ति, गुणनिष्ठ जातिप्रत्यक्षमपि कुर्वन्ति। अन्यानि इन्द्रियाणि यथा चक्षुः ते रसनं, घ्राणम्, एकं वर्तते श्रोत्रम्। तर्हि यदा गुणप्रत्यक्षं भवति तदा गुणप्रत्यक्षे कः सन्निकर्षः अपेक्षते? तर्हि संयुक्तसमवायः। संयुक्तसमवाय सन्निकर्षेण गुणस्य प्रत्यक्षं भवति।
यदा अत्र पुष्पं वर्तते, यादृशम् यदा पुष्पं स्यात्, एतत् पुष्पमस्ति। तर्हि एतस्य पुष्पस्य घ्राणेन प्रत्यक्षं न भवति, अपि तु पुष्पे वर्तमानः यः गन्धः तं गन्धं घ्राणं गृह्णाति, है ना। घ्राणेन्द्रिय पुष्पवर्ती यह गन्धः अस्ति तं गन्धमेव जानाति, न तु पुष्पमपि। पुष्पस्य प्रत्यक्षं घ्राणेन्द्रियेण न भवति, पुष्पवर्ती न गन्धस्य प्रत्यक्षं भवति। तर्हि अयं गन्धः इति व्याख्यानं। तर्हि आदौ घ्राणस्य संयोगसम्बन्धः पुष्पेन, अनन्तरं समवायः गच्छति गन्धे। तर्हि संयुक्त समवाय सम्बन्धेन घ्राणेन्द्रियेण गन्धस्य प्रत्यक्षं भवति। पुनः गन्धवृत्ति या जातिः गन्धत्व जाति, क्या जाति? गन्धत्व जाति, अर्थात गुणवृत्ति। एक ध्यान दीजिए, द्रव्य के प्रत्यक्ष में संयोग संबंध कारण है। द्रव्य में रहने वाला जो कोई है, गुण हो अथवा द्रव्य की जाति हो, उस जाति के अथवा गुण के प्रत्यक्ष के लिए संयुक्त समवाय सन्निकर्ष लगता है। और गुण में रहने वाली जो जाति है, उस जाति के प्रत्यक्ष के लिए संयुक्त समवेत समवाय संबंध चाहिए। कौन सा संबंध चाहिए? संयुक्त समवेत समवाय संबंध चाहिए। इसी संबंध से जाति का प्रत्यक्ष होगा, क्योंकि घ्राण संयुक्त पुष्प में समवेत है गंध, और गंध में समवाय संबंध से रहता है गंधत्व। तो उस गंधत्व के प्रत्यक्ष के लिए घ्राण संयुक्त समवेत समवाय सन्निकर्ष लगा। वैसे ही रसनेन्द्रिय अपने रस का ग्रहण करते समय संयुक्त समवाय संबंध, और रस में रहने वाले जाति के प्रत्यक्ष लिए संयुक्त समवेत समवाय संबंध। वैसे ही चक्षुरेंद्रिय घट का ग्रहण करता है तब संयोग संबंध, घट में रहने वाले रूप को जानेगा तब संयुक्त समवाय, रूप में रहने वाली रूपत्व जाति को जानेगा तो संयुक्त समवेत समवाय संबंध। त्वचेंद्रिय भी घट को देखेगा तब, जब घट का स्पर्श करेगा तब संयोग संबंध, घट में रहने वाला स्पर्श को जानेगा तब संयुक्त समवाय, और स्पर्श में स्पर्शत्व धर्म को जानेगा तब संयुक्त समवेत समवाय। इन संबंधों से इनका ग्रहण होता है। बचे तीन संबंध, समवाय और समवेत समवाय। ये जो श्रोत्र है, ये श्रोत्र किम रूप है? ये सभी इंद्रियां जो पंचमहाभूत है उनसे अलग थी। चक्षु अग्नि ही नहीं, साक्षात अग्नि ही चक्षु नहीं, ये अलग इंद्रिय है। लेकिन श्रोत्रेंद्रिय की समस्या अलग है। श्रोत्रेंद्रिय आकाश से अलग नहीं है, आकाश ही श्रोत्रेंद्रिय है। कौन सा आकाश? तो बताया करुण षष्कुल्यवच्छिन्न आकाश, इसे हम श्रोत्र कहते हैं। आकाश ही श्रोत्र है। आकाश और श्रोत्रेंद्रिय ये अलग अलग चीज नहीं है, बस कर्ण षष्कुली की उपाधि लगने मात्र से सह आकाश श्रोत्रेंद्रियं भवति। श्रोत्रेंद्रिय आकाश पृथक नास्ति। आकाश शब्द पुल्लिंगे अपि चलति, नपुंसकलिंगे अपि चलति। तर्हि तत्र या कदाचित् पुल्लिंग कदाचित् नपुंसकलिंग उभयोः प्रयोगः भविष्यति।
तर्हि आकाश श्रोत्रं द्वयम् एकमेव अत्र भेदः नास्ति। तस्मात् श्रोत्रेन्द्रियस्य आकाशेन संयोगः भवति इति वक्तुमेव न शक्यते। भेदे संयोगः भवति। इदानीम् एतत् आवरणम् इयं लेखनी, आवरणलेखन्योः भेदः वर्तते, अतः अनयोर्मध्ये संयोगः सम्भवति। यदि लेखनी आवरणोभयोर्मध्ये भेदः नास्ति चेत् तत्र संयोगः कथं स्यात्? अर्थात् श्रोत्रसंयुक्तम् आकाश इति वक्तुं न शक्यते। तस्मात् संयोगसम्बन्धस्य अपेक्षा नास्ति। हाँ, श्रोत्रम् आकाश, अत्र तु आकाश एव श्रोत्रं, तर्हि आकाशस्य प्रत्यक्षं तु भवत्येव नेतेन संयोगः अपि न भवति। तर्हि आकाशवर्ती अर्थात् अत्रैव यः शब्दः वर्तते, शब्द श्रोत्रयोर्मध्ये कश्चन सम्बन्धः भवितुमर्हति। ते अनयोर्मध्ये कः सम्बन्धः? श्रोत्रं गुणः, गुणी, श्रोत्रं गुणी, शब्दः गुणः, गुणगुणिनोः समवायः सम्बन्धः अस्ति। तर्हि आकाश अर्थात् श्रोत्र शब्दयोर्मध्ये समवायः सम्बन्धः। तर्हि श्रोत्रेण शब्दस्य समवायसम्बन्धेन प्रत्यक्षं भवति। तर्हि समवाय कदापि शब्दस्य, कस्यापि शब्दस्य श्रोत्रेन्द्रियेण प्रत्यक्षं भवति, तदा अनयोर्मध्ये सम्बन्धः कः? समवायसम्बन्धः। अनयोः अर्थात इनके बीच, इनके बीच है ना, इन दोनों के बीच का संबंध है समवाय संबंध। पुनः शब्द प्रत्यक्षे समवाय संबंध, शब्दे विद्यमान या जाति शब्दत्व जाति तस्य केन संबंधेन प्रत्यक्षं भविष्यति? तर्हि समवेत श्रोत्रे समवाय संबंधेन कः अस्ति? शब्दः। तत्र कस्य समवायः? शब्दत्वस्य। तर्हि शब्दत्वस्य प्रत्यक्षं श्रोत्र समवेत समवाय संबंधेन भवति इति एवं पंचानां संबंधानां विचारः। अन्तिमः सम्बन्धः विशेषण विशेष भावः सम्बन्धः। विशेषण विशेष भावः इत्यत्र समासं कृत्वा वयं कथम् अर्थः भवति इति पश्यामः। आदौ विशेषणञ्च विशेषञ्च, विशेषण विशेष वाले ना, विशेषणञ्च विशेषञ्च ते विशेषण विशेष्ये। वदन्तु वदन्तु सर्वे। विशेषणञ्च विशेषञ्च ते विशेषण विशेष्ये इति इतरेतर द्वन्द्व समासः। भवन्तः अलिखन् वा? एतत्तु प्रागेव अहम् अलेखयम्, भवन्तः अलिखन् न वा? पश्यन्तु। विशेषणञ्च विशेषञ्च, अरे लिखितं न वा इति पश्यतु आदौ। भवतः सञ्चिका कुत्र अस्ति एतस्य? तत्र लेखनम् अभवत् इति प्रतीयते। न जानामि, लिखितम् आदौ लिखितं सः। विशेषणञ्च विशेषञ्च इति विशेषण विशेष्ये इतरेतर द्वन्द्वः। अनन्तरं षष्ठीकुर्वन्तु एतस्य विशेषण विशेष्ययोः भावः, विशेषण विशेष्ययोः भावः इति विशेषण विशेष्य भावः। तदनन्तरम् एकं वार्तिकम् उक्तं, द्वन्द्वान्ते श्रूयमाणं पदं प्रत्येकम् अभिसंबध्यते। किं वाक्यमस्ति? द्वन्द्वान्ते श्रूयमाणं पदं प्रत्येकम् अभिसंबध्यते इति सूत्रानुरोधेन अत्र पदं वर्तते भाव इति पदं। तर्हि उभयेन सह तस्य सम्बन्धः भविष्यति। विशेषणेन सह विशेष्येन सह च तदा किं भविष्यति?
विशेषण भावः विशेष्य भावः इति द्वौ शब्दौ निष्पद्येते। विशेषण भावः विशेष्य भावः, भावः अर्थात् ता, भाव बोधनाय एव संस्कृते त्व तल इति प्रत्ययो भवतः। भावार्थे भाव शब्दं निष्कास्य तस्य स्थाने ता अथवा त्व शब्दं योजयितुं प्रत्ययं योजयितुं शक्नुमः। तदा किं भविष्यति? ता योजयामः चेत् विशेषणता, तल प्रत्यय अस्ति, स्त्रीलिङ्गे एव चलति तत् ता भवति। विशेषणता, विशेष्य भावः अर्थात् विशेषणता, विशेषण भावः अर्थात् विशेषणता। तर्हि इदानीं द्वौ सम्बन्धौ सिद्ध्यतः एकः विशेषणता सम्बन्धः, द्वितीयः विशेष्यता सम्बन्धः। तर्हि एतौ द्वौ अपि सम्बन्धौ अभाव प्रत्यक्षे कारणे भवतः। एतौ द्वौ अपि सम्बन्धौ अभाव प्रत्यक्षे कारणे भवतः। कारणे द्विवचनमस्ति, सम्बन्धौ पुल्लिङ्गे, कारणे नपुंसकलिङ्गे, अतः एव भेदः। अभाव प्रत्यक्षे यथा अभावस्य प्रतीतिर्द्विविधा, अभावस्य प्रतीतिर्द्विविधा, एका अभाव विशेष्यात्मिका, अपरा अभाव विशेषणात्मिका। एकस्यां प्रतीतौ अभावः विशेष्यः भवति, एकस्यां प्रतीतौ अभावः विशेषणं भवति। यथा घटा भाववत् भूतलम्, इयम् एका प्रतीतिः। भूतले घटाभावः इति द्वितीया प्रतीतिः। प्रथमा प्रतीतिः घटाभाववत् भूतलम्, द्वितीया प्रतीतिः भूतले घटाभावः। पूर्व प्रतीतौ अर्थात् प्रतीति अर्थात् ज्ञानम्, अयं ज्ञानस्य आकारः। किम्? अयं ज्ञानस्य आकारः, ज्ञानस्य स्वरूपम्। तर्हि प्रतीति अर्थात् ज्ञानम्। तर्हि अस्मिन् ज्ञाने भूतलं विशेष्यम्। वत् अपि घटभावो वत्, अत्र घटभावः विशेषणम्। घटभावः विशेषणं, भूतलं विशेष्यम्। तर्हि घटाभाव अभाव विशेषणात्मिका प्रतीतिः। यस्यां प्रतीतौ अभावः विशेषणम् अस्ति तादृशी प्रतीति इयम्। अर्थात् एतस्याः अत्र अभाव प्रत्यक्षस्य कृते विशेषणता सन्निकर्षः कारणः। यस्यां प्रतीतौ घटाभावः विशेष्यः अस्ति, अस्य अत्र अभाव प्रत्यक्षे विशेष्यता सन्निकर्षः कारणः। तत्र विशेष्यता सन्निकर्षः, अत्र विशेषणता। यतोहि चक्षुषे यदि अभाव प्रत्यक्षं भवति तदा आदौ चक्षुषः साक्षात् चक्षुषः अभावेन सह संयोगः न भवति। तर्हि चक्षुषः आदौ भूतलेन संयोगः, तर्हि चक्षुसंयुक्तं भूतलं, तत्र यत् घटाभाववत् भूतलं, घटाभाववत्, तर्हि भूतलं विशेष्यः। यः गुण तत्र धर्मः अस्ति घटभावः, तर्हि विशेषणं। तर्हि घटभावे विशेषणम् अस्ति, भूतले विशेषणम् अस्ति घटाभावः विशेषणं। तर्हि एतत् विशेषणं, विशेषणे अस्ति धर्मः विशेषणता, विशेषणे धर्मः वर्तते विशेषणता। तर्हि घटाभाव प्रत्यक्षे
क सन्निकर्ष करण चक्षु संयुक्त भूतल विशेषणता, चक्षु संयुक्त विशेषणता किंवा चक्षु संयुक्त विशेषणता सन्निकर्षेण घटाभावस्य प्रत्यक्षं भवति इति प्रथम विचार है कि नहीं। द्वितीय प्रतीतौ घटाभाव विशेषणं नास्ति, विशेष्य वर्तते। प्रथमान्तं विशेष्यं सप्तम्यन्तं विशेषणम् इति तेषां नियमः। तर्हि अत्रापि कार्यं तु तथैव भवति। चक्षुसंयुक्तं भूतलमेव, केवलं तत्र भूतले कुत्रचित् घटाभावो विशेष्य अस्ति, कुत्रचित् विशेषणमस्ति। अयमेव भेदः। तर्हि चक्षुसंयुक्तं भूतलं तत्र घटाभावः अस्ति विशेषः, विशेष्य घटाभावः विशेष्य, अत्र अतः घटाभावे अस्ति विशेष्यता, घटाभावे का विशेष्यता। तर्हि अस्मिन् स्थले घटाभावस्य प्रत्यक्षं चक्षु संयुक्त विशेष्यता सन्निकर्षेण भवति। अत्र उभयोः मध्ये भेदः। ये ध्यान देना है, वाक्य में विशेष्य कौन है और विशेषण कौन है। वाक्य में जगह ये नहीं देखना है। वाक्य प्रयोग करते समय हमने किसे विशेषण बनाया है और किसे विशेष्य बनाया है, उसके अनुसार उसके संबंध का निर्णय होता है। वाक्य में प्रयोग करते समय देखना है, कभी भी वान आया ना, जिसके आगे वान हो वो विशेषण ही है। जैसे घटाभाववान किया गया तो वान जिसके आगे है वह विशेषण समझो, और सप्तमी वाला है वह विशेषण समझो, ठीक ना। और प्रथमांत यह कभी भी विशेष ही रहता है। इस तरह से यह प्रत्यक्ष खंड का हम लोगों ने विचार किया था। ये ध्यान में है ना, प्रत्यक्ष खंड भी। अब बचा हुआ आगे का, अब अनुमान खंड हम आरंभ करेंगे। उस अनुमान खंड का विचार कल होगा, चलेगा। ओम पूर्णमदः पूर्णमिदं पूर्णात्